हरिः ॐ ॐ श्री गुरुभ्यो नमः हरिः ॐ नमः सर्वेभ्यः सर्वेषां हार्दं स्वागतम् आदौ प्रार्थनां कुर्मः अजन्निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परन्निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम गुरुरेव गतेर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो ज्ञानं देहि स्मृतिं देहि विद्यां देहि सरस्वती प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकां वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दम् कृष्णौ वन्दे जगद्गुरुं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। धन्यवादः सर्वेभ्यः। अद्य वयं चतुर्थः श्लोकं पश्यामः। अद्य पञ्चमः इति अस्ति, परन्तु चतुर्थः श्लोकः अस्तु। इदानीं श्लोकः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः अत्र ऋ एतत् भी महाप्राण ध महाप्राण च महाप्राणः भी महाप्राणः दैः अत्र महाप्राण अस्ति ऐत्वम् अस्ति अनन्तरं विसर्ग अस्ति विसर्गानन्तरं पकार अस्ति अतः उपध्मानीयः भवति ब्रह्म एतद् ब्रह्म ह प्रथमं मकार उच्चारणं अनन्तरं हकार ब्रह्म ह इति ब्रह्म नास्ति ब्रह्म अत्र पूर्वे उक्त दृष्टवन्तः किल वयं तदेव ब्रह्म अनन्तरं पद ऐत्वं शकार चकार ऐत्व पदैश्चैव इति भवति मद्भि अत्र महाप्राणमस्ति मद्भिर् अत्र भवति विनिश्चितैः इति अस्तु। इदानीं पदच्छेदः ऋषिभिः बहुधा गीतं छन्दोभिः विविधैः पृथक् ब्रह्मसूत्रपदैः संस्थपदं च एव हेतुमद्भिः विनिश्चितैः इत्येव भवति। अनन्तरम् अन्वयः एवमस्ति अत्र तदिदं पूर्वतनश्लोके अग्रिमभागः विविधैः छन्दोभिः ऋषिभिः हेतुमद्भिः विनिश्चितैः ब्रह्मसूत्रपदैश्च बहुधा पृथक् गीतम् इत्येव भवति। अनन्तरं पदार्थः तदिदम् अत्र विविधैः नानाविधैः अत्र तद्विषये अत्र पूर्वतनश्लोके यद् आसीत् तद्विषये इत्येव विविधैः अत्र नानाविधैः छन्दोभिः वेदैः ऋषिभिः वसिष्ठादिभिः मुनिभिः हेतुमद्भिः युक्तैः इति भवति। अनन्तरं ब्रह्मसूत्रपदैश्च उपनिषद् वाक्यैश्च इति भवति। बहुधा अत्र ध्यानधारणादि विषयत्वेन इति पृथक् पार्थक्येन इति भवति। गीतम् अत्र प्रतिपादितम् इति भवति। अनन्तरं तात्पर्यम् एवमस्ति अत्र सोऽयं क्षेत्रसम्बन्धी क्षेत्रज्ञसम्बन्धी च विषयः यद्यपि वसिष्ठादिभिः ऋषिभिः नित्य काम्यकर्म प्रतिपादकैः अत्र नित्यनैमित्तिककाम्यकर्म प्रतिपादकैः वेदैः अनन्तरं
युक्तुपेतैः इति अनन्तरं विनिश्चितैः इत्येव भवति। उपक्रमोपसंहारपर्यालोचनेन इति एकार्थकत्वेन निर्णीतैः ब्रह्मसूत्रैः उपनिषद् वाक्यैः च ध्यानाधारण आदिविषयत्वेन पृथक् पृथक् एव निरूपितः तथापि संक्षेपेण कथयामि इत्येव अत्र उक्तमस्ति। अनन्तरम् अत्र ऋषिभिः वसिष्ठादिभिः बहुधा बहुप्रकारं गीतं कथितं छन्दोभिः छन्दांसि ऋगादीनि तैः छन्दोभिः विविधैः नानाभावैः नानाप्रकारैः पृथक् विवेकतः गीतं किञ्च ब्रह्मसूत्रपदैश्च एव ब्रह्मणः सूचकानि वाक्यानि ब्रह्मसूत्राणि तैः पद्यते अत्र गम्यते ज्ञायते इत्येव इति तानि पदानि उच्यन्ते तैरेव च क्षेत्रक्षेत्रज्ञ यथात्म्यं गीतम् इति अनुवर्तते इत्येव आत्मेत्येवोपासीत इत्येव आदिभिः ब्रह्मसूत्रपदैः इति आत्मज्ञायते। अनन्तरं हेतुमद्भिः युक्तैः विनिश्चितैः निस्संशयरूपैः निश्चितप्रत्ययोत्पादकैः इति अर्थः बहु अस्ति अत्र भाष्यं वदति इत्येव। इदानीं श्लोकः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। हरिः ओम्। ऋषिभिः बहुधा गीतं छन्दोभिः विविधैः पृथक् ब्रह्मसूत्रपदैः च एव हेतुमद्भिः विनिश्चितैः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतम् Something wrong with my किम् अभवत्? net problem? ऋषिभिर्बहुधा गीतं न श्रूयते वा भगिनी? सम्यक् श्रूयते भगिनी। श्रूयते वा? महोदय, वेंकटेश्वरन महोदय। ओके, I'll count someone else. कमला भगिनी। नमस्ते। ऋषिभिर्बहुधा गीतम् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः
हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतम् ऋषिभिर्बहुधा गीतम् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् छन्दोभिविविधैर्पृथक् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव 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 हेतुमद्भिर्विनिश्चितैः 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 ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः सम्यक् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः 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 ऋषिभिर्बहुगीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् लैफ् अत्र ब्रह्मसूत्रप विविधैः उपद्मानीय खलु छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः अग्रिमश्लोकः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः
बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। अत्र भू दीर्घमः प्रणः हङ्कारः अनुनासिक खकार अत्र मिलित्वा अस्ति। बुद्धि महाप्राणः वकार अपि च यकारः खकार तकार बुद्धिरव्यक्त अव्यक्त इति भवति। इन्द्रिय नकार दकार रेप इकार दशै ऐत्वं भवति। अनुस्वरानन्तरं चकार अस्ति अतः परसवर्ण अनुनासिक भवति। अत्र पञ्च अत्र ञकार चकार पञ्च इति वक्तव्यं। पञ्च इति अस्ति चेन्द्रिया इति। ओके इदानीं पदच्छेदः महाभूतानि अहङ्कारः बुद्धिः अव्यक्तं एव च इन्द्रियाणि दश एकं च पञ्च इन्द्रियगोचर पञ्च च अत्र पञ्च च इन्द्रियगोचराः इत्येव भवति। अनन्तरम् अत्र अग्रिमश्लोकमपि मिलित्वा अस्ति। इच्छा द्वेषः सुखं दुःखं संघातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं संघातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अत्र छ महाप्राणम् अस्ति दीर्घ अस्ति। अत्र विसर्गानन्तरं सा अस्ति अतः विसर्गस्य सकारः। अत्र अनुस्वारानन्तरं धकार अस्ति परस्वर्ण नकारः। अत्र विसर्गानन्तरं खकार अस्ति अत्र जिह्वामूलीयः। संघा अत्र महाप्राणमस्ति अनुनासिकः अपि। शकार चकार धृ महाप्राणः ऋकार। एतत् अत्र तकार प्रथम वक्तव्यम्। एतत् इति केवल एतत् क्षेत्रं मास्तु। एतत् क्षेत्रम् एतत् क्षेत्रम् इत्येव। अनन्तरं हृ अत्र हृ मध्ये अस्ति ऋकार। इदानीं पदच्छेदः एवमस्ति। इच्छा द्वेषः सुखं दुःखं संघातः चेतना धृतिः एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। सविकारम् उदाहृतं मिलित्वा अस्ति। अस्तु इदानीम् अन्वयः अत्र श्लोक द्वयमत्र मिलित्वा एव अस्ति। अन्वयः अत्र महाभूतानि अहङ्कारः बुद्धिः अव्यक्तम् एव च दश एकञ्च इन्द्रियाणि पञ्च इन्द्रियगोचराः च इच्छा द्वेषः सुखं दुःखं संघातः चेतना धृतिः च एतत् सविकारं समासेन क्षेत्रम् उदाहृतम् इत्येव। अनन्तरं पदार्थः एवमस्ति। अत्र महाभूतानि पृथिव्यादीनि पञ्च इति। अहङ्कारः अहंभावः अभिमानः इत्येव भवति। बुद्धिः महत्तत्वम् अव्यक्तं मूलप्रकृतिः इन्द्रियाणि नेत्रादीनि इन्द्रियगोचराः अत्र इन्द्रियविषयाः शब्दादयः इत्येव भवति। संघातः अत्र शरीरं चेतना ज्ञानं प्राणशक्ति इति अपि वक्तुं शक्यते। सविकारम् अत्र विकारसहितम् इति उदाहृतम् उक्तम् इत्येव भवति। अनन्तरम् अत्र द्वितीयश्लोके किमस्ति अत्र मिलित्वा पर्याप्तम्। अत्र पदार्थः तात्पर्यम् एवम् अस्ति। अत्र पृथिवी जलं तेजः वायुः आकाशः चेति पञ्चभूतानि इति उक्तवन्तः किल। तदेव पञ्चभूतानि अहङ्कारः महान्नामिका बुद्धिः प्रकृतिः श्रोत्रं त्वक् चक्षुः रसना घ्राणं चेति पञ्च ज्ञानेन्द्रियाणि अस्ति। अत्र वाक् पाणिः पादः पायुः उपस्थाश्चेति पञ्च कर्मेन्द्रियाणि। अत्र शब्दः स्पर्शः रूपं रसं गन्धः च इति पञ्च तन्मात्राः इच्छादयः च सप्त एतेषां समूहः विकारविशिष्टः भवति। तत् क्षेत्रम् इति कथ्यते। क्षेत्रं किम् इति कथ्यते इत्युक्ते अत्र समानम् उत्तरमस्ति। अत्र सर्वम् अस्ति अत्र। अस्तु इदानीम् अत्र महाभूतानि अत्र महान्ति च तानि
सर्वविकारव्यापकत्वात् भूतानि च सूक्ष्माणि अत्र स्थूलानि तु इन्द्रियगोचरशब्देन अभिधायिष्यन्ते अहङ्कारः इत्येव अत्र महाभूतकारणम् अहं प्रत्ययलक्षणः इत्येव भवति अहङ्कारकारणं बुद्धिः भवति अत्र अध्यवसायलक्षणा तत्कारणम् अव्यक्तमेव च न व्यक्तम् अव्यक्तम् इत्येव अव्याकृतम् ईश्वरशक्तिः मम माया दुरत्यय इति वयं दृष्टवन्तः पूर्वे अनन्तरम् अत्र सप्तमाध्याये अत्र अस्ति इति उक्तम् एव शब्दः प्रकृत्यवधारणार्थः इत्येव एतावत्येव अष्टधा भिन्ना प्रकृति इति दृष्टवन्तः च शब्दः भेदसमुच्चयार्थः इन्द्रियाणि दश अत्र श्रोत्रादीनि पञ्च बुद्ध्युत्पादकत्वात् इति बुद्धीन्द्रियाणि वाक्पण्यादीनि पञ्चकर्मनिवर्तकत्वात् कर्मेन्द्रियाणि तानि दश अत्र एकञ्च किं तत् इत्येव अत्र मनः एकादशम् अत्र सङ्कल्पाध्यात्मकम् इत्येव पञ्च च अत्र इन्द्रियगोचराः शब्दादयः विषयाः इति अनन्तरं तानि एतानि संख्याः 24 तत्त्वानि आचक्षते इति अथ इदानीम् अत्र आत्मगुणा इति यान चक्षते वैशेषिकाः तेऽपि अत्र क्षेत्रधर्म एव न तु क्षेत्रज्ञस्य इत्याह अत्र भगवान् उक्तवान् अत्र अनन्तरम् इच्छा अत्र यज्जातीयं सुखहेतुमर्थम् उपलब्धवान् पूर्वं पुनः तज्जातीय उपलभमानः समाधातुमिच्छति सुखहेतुरिति सा इयम् इच्छा अन्तःकरणधर्मः इति अत्र ज्ञायत्वात् क्षेत्रं तथा द्वेषः यज्जातीयवर्थं सुखहेतुत्वेन अनुभूतवान् पुनः सज्जातीयमर्थम् उपलभ्यमानः सज्जातीयम् अर्थम् उपलभमानः तं द्वेष्टि इति सोऽयं द्वेषः ज्ञेयत्वात् क्षेत्रमेव तथा सुखम् अनुकूलं प्रसन्नत्वात् अनन्तरं ज्ञेयत्वात् क्षेत्रमेव इति दुःखं प्रतिकूलत्मकम् इत्येव ज्ञेयत्वात् तदपि क्षेत्रम् इति उक्तमस्त्र अनन्तरम् अत्र अतः सङ्गातः अत्र देहेन्द्रियाणां संहतिः तस्याम् अभिव्यक्त्यन्तकरणवृत्तिः तप्त इव लोहपिण्डे अग्निः इति भवति इति अत्र आत्मचैतन्यभासरसविद्धा चेतना सा च क्षेत्रज्ञेयत्वात् अनन्तरं धृतिः यया अवसादप्राप्तानि देहेन्द्रियाणि ध्रियन्ते स च ज्ञेयत्वात् क्षेत्रम् इति सर्वान्तकरणधर्मोपलक्षणार्थम् इच्छादिग्रहणं यत उक्तम् उपसंहरति इत्येव एतत् क्षेत्रं समासेन सविकारं सह विकारेण महदादिना उदाहृतम् उक्तं यत्र तदेव अत्र उक्तमस्ति इत्येव अस्ति इदानीं श्लोकः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः हेमावती भगिनी आं भगिनि महाभूतानि महाभूतानि अहङ्कारः अहङ्कारः बुद्धिः बुद्धिः अव्यक्तम् येव च इन्द्रियाणि दश एकं च पञ्च च इन्द्रियगोचराः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः
बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः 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 महाभूतान्यहङ्कारः महा महाभूतान्यहङ्कारः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव च बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः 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 महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशकैञ्च दशैकञ्च आं भगिनि इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः पञ्चचेन्द्रियगोचराः तत् सम्यक् अस्ति गोचराः वदतु दशैकञ्च दशै नास्ति इन्द्रियाणि दशैकञ्च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रिय महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः सम्यक् मगा नास्ति महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च
दशैकञ्च पञ्चचेन्द्रियगोचराः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः. सम्यक्. Thank you. अभवत् वा? अग्रिमश्लोकः पञ्चश्लोकाः मिलित्वा अस्ति. तदग्रिम इदानीम् एतत् श्लोकं पश्यामः. इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्. सौम्या भगिनी. इच्छा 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 द्वेषः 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 सुखं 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 दुःखं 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 सङ्घातः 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 चेतना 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 धृतिः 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 एतत् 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 क्षेत्रं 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 समासेन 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 सविकारं सविकारं सविकारम् उदाहृतम्. उदाहृतम् उदाहृतम्. इच्छा द्वेषः सुखं दुःखं इच्छा द्वेषः सुखं दुःखम् इच्छा द्वेषः सुखं दुःखम्. एकवारम् इच्छा इच्छा द्वेषः सुखं दुःखम्. सङ्घातश्चेतना धृतिः सङ्घातश्चेतना धृतिः सङ्घातश्चेतना धृतिः. एतत् क्षेत्रं एतत् क्षेत्रम् एतत् क्षेत्रं समासेन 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 सविकारमुदाहृतम्. सविकारमुदाहृतम् सविकारमुदाहृतम्. सम्यक्. इच्छा द्वेषः सुखं दुःखम् इच्छा द्वेषः सुखं दुःखम् इच्छा द्वेषः सुखं दुःखम्. सङ्घातश्चेतना धृतिः सङ्घातश्चेतना धृतिः सङ्घातश्चेतना धृतिः. एतत् क्षेत्रं समासेन एतत् क्षेत्रं समासेन एतत् क्षेत्रं समासेन सविकारमुदाहृतम्. सविकारमुदाहृतम् सविकारमुदाहृतम्. इच्छा द्वेषः सुखं दुःखम् इच्छा द्वेषः सुखं दुःखम् इच्छा द्वेषः सुखं दुःखम्. सङ्घातश्चेतना धृतिः सङ्घातश्चेतना धृतिः सङ्घातश्चेतना धृतिः. एतत् क्षेत्रं समासेन एतत् क्षेत्रं समासेन एतत् क्षेत्रं समासेन सविकारमुदाहृतम्. सविकारमुदाहृतम् सविकारमुदाहृतम्. इच्छा वदतु वदतु. इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्. इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्. क्षम्यतां भगिनि. चिन्ता नास्ति.
इच्छा द्वेषः सुखं दुःखं सङ्गातश्चेतना कृतिः अत्र षकार अपि अस्ति सङ्गातश् सङ्गातश्चेतना कृतिः वन् सेकेण्ड् सङ्घातश्चेतना चेतना हा सङ्गातश्चेतना कृतिः एतच्चेत्रं समासेन सविकारमुदाहृतम् इच्छा द्वेषः सुखं दुःखं सङ्गातश्चेतना कृतिः एतच्चेत्रं समासेन सविकारमुदाहृतम् इच्छा द्वेषः सुखं दुःखं सुखन् सङ्घात अत्र नकार अपि अस्ति सुखन् दुःखम् सुखं दुःखं सङ्गादश्चेदना धृतिः एतच्चेत्रं समासेन सविकारमुदाहृतम् इच्छा द्वेषः सुखं दुःखं सुखन् दुःखम् अत्र जिह्वामूल्य भवति पूर्वे अत्र नकार अस्ति किल सारी धकार अस्ति किल अनुस्वारानन्तरम् अतः अत्र विसर्ग रूल् अस्ति किल सुखन् दुःखम् इच्छा द्वेषः सुखं दुःखं सङ्गादश्चेतना धृतिः एतच्चेत्रं अत्र एतत् क्षेत्र नास्ति एतत् एतत् क्षेत्रं समासेन सविकारमुदाहृतम् इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अग्रिम पञ्चश्लोकाः मिलित्वा सन्ति किं कुर्मः अस्तु एकवारं पठामि अनन्तरम् एकं कृत्वा गच्छामः अमानित्वमदम्बित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः अमानित्वमदम्बित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि मयि चानन्ययोगेन भक्तिरव्यभिचारिणी
विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञानानित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानै यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानै यदतोऽन्यथा। अत्र पञ्च श्लोकाः मिलित्वा सन्ति। सर्वम् एकैकं पश्यामः। मिलित्वा अन्वयं वदामि इदानीम्। अत्र अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिः आर्जवं पदच्छेदः प्रथमं वक्तव्यमस्ति। अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिः आर्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः इत्येव। अनन्तरम् अन्वयः तदेव अस्ति। अत्र अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिः आर्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहः तद् अत्र अग्रे अपि अस्ति सन्ति। अत्र पुनः अनन्तरं वदामः। इदानीम् एकश्लोकम् एव पश्यामः। अस्तु, एतद्देव अन्वयमपि समानम् एव भवति। अत्र पदार्थः अमानित्वम् अत्र आत्मश्लाघरहितम् इत्येव भवति। अदम्भित्वम् अत्र दम्भाभावः इति। अहिंसा अपीडनं क्षान्तिः सहनम् आर्जवम् अवक्रत्वम् आचार्योपासनं गुरुसेवा इत्येव भवति। इन्द्रियनिग्रहः जानाति भवन्तः तदेव। अनन्तरं सरलम् एव अस्ति। शौचम् अत्र बाह्य शुद्धिः इति। स्थैर्यम् अन्तःकरणस्थिरता आत्मविनिग्रहः मन इन्द्रिय शरीरसहित इन्द्रियनिग्रहः इत्येव भवति इत्येव अत्र अस्ति। अस्तु, इदानीं तात्पर्यम् अपि मिलित्वा एव अस्ति। राहित्यं दम्भाभावः अपीडनं क्षमा अवक्रत्वं गुरुशुश्रूषा शुद्धिः धृतिः शरीरेन्द्रियनिग्रहः इन्द्रियविषयेषु अप्रीतिः अहङ्कार अग्रिमम् अस्ति। तद् अनन्तरं पश्यामः। तदेव अत्र सन्ति। अस्तु, एकनिमिषम्। बाह्यान्तरा शुद्धिः मनः अपि च इन्द्रियनिग्रहः शरीरनिग्रहः सर्वम् अत्र स्थिरता अन्तःकरणस्थिरता तदेव अत्र अस्ति। इदानीम् अत्र अमानित्वम् अत्र मानिनः भावः मानित्वम् आत्मनः इत्येव। श्लाघनं तदा भावः अमानित्वम् इत्येव भवति। अदम्भित्वम् अदम्भित्वम् अत्र स्वधर्म प्रकटीकरणं दम्भित्वं तदाभावः अदम्भित्वम् इत्येव। अहिंसा अहिंसनं प्राणिनाम पीडनं क्षान्तिः परापराधप्राप्तौ अविक्रिया आर्जवं ऋजुभावः अवक्रत्वम् आचार्योपासनं मोक्षसाधनोपदेष्टुः आचार्यस्य शुश्रूषादि प्रयोगेण सेवनम् इत्येव। अनन्तरम् अत्र शौचं कायमलानाम् इत्येव। शौच इत्युक्ते शरीरस्य मलानां मृज्जलाभ्यां प्रक्षालनम् इत्यादिः भवति। अत्र अन्तश्च मनसः प्रतिपक्षभावनया अत्र रागादिमलानाम् अपनयनं शौचम् इति। अत्र स्थैर्यं स्थिरभावः मोक्षमार्गे एव कृताध्यवसायत्वम् इत्येव भवति। अनन्तरं आत्मविनिग्रहः आत्मनः अपकारकस्य आत्मशब्दवाच्यस्य कार्याकरणसङ्घातस्य विनिग्रहः इत्येव। स्वभावेन सर्वतः
प्रवृत्तस्य सन्मार्गे एव निरोधः विनिग्रहः इत्येव अत्र भाष्यं भवति। इदानीं श्लोकः अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। हरि ओम भगिनी। अमानित्वम् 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 अदम्भित्वम् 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 अहिंसा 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 क्षान्तिः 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 आर्जवम् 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 आचार्योपासनम् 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 शौचम् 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 स्थैर्यम् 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 आत्मविनिग्रहः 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 ग्रहः अमानित्वमदम्भित्वम् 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 अहिंसा क्षान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचम् आचार्योपासनं शौचम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः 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 ग्रहः अमानित्वमदम्भित्वम् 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 अहिंसा क्षान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचम् आचार्योपासनं शौचम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः धैर्यमात्मविनिग्रहः धैर्यमात्मविनिग्रहः अमानित्वमदम्भित्वम् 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 अहिंसा क्षान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचम् आचार्योपासनं शौचम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः धैर्यमात्मविनिग्रहः धैर्यमात्मविनिग्रहः अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः
अमानित्वं मदम्भित्वम् अहिंसा शान्तिरार्जवम् शान्ति आचार्यो शान्ति नास्तिक्षा शान्ति अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः अमानित्वं मदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं तौ नास्ति शौ शङ्कर शौचं स्थैर्यमात्मविनिग्रहः अमानित्वमदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः अमानित्वमदम्भित्वम् अहिंसा शान्तिरार्जवम् शा नास्तिक्षा शान्तिरार्जवम् आचार्योपासनं शौचं तौ नास्ति शा शङ्कर शौचं स्थैर्यमात्मविनिग्रहः अमानित्वमदम्भित्वम् अहिंसा शान्तिरार्जवम् सकार अहिंसा शकार नास्ति सकार अहिंसा अहिंसा शान्तिरार्जवम् पुनः शा वदति अहिंसा शान्तिरार्जवम् क्षान्ति अहिंसा क्षान्तिरार्जवम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः विसर्ग अमानित्वमदम्भित्वम् अहिंसा शान्तिरार्जवम् शान्ति नास्ति क्षान्ति अहिंसा शान्तिरार्जवम् विसर्ग अत्र रेप अस्ति अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः अमानित्वमदम्भित्वम् अहिंसा शान्तिरार्जवम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः शान्तिः इत्युक्ते अत्र क्षमाभावः इति अत्र अर्थं शान्ति अन्यत् अर्थः खलु शान्ति नास्ति अत्र क्षान्ति क्षमा इति अभवत् किल अस्तु अग्रिमश्लोकः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् अत्र एतद् समस्त पदमस्ति एकवारं वक्तव्यम् इन्द्रियार्थेषु अत्र महाप्राणमस्ति ते रेप अस्ति वै एतद् वै हङ्कार जानाति जन्म मृत्यु तकार उकार यकार उकार भवति व्याधि महाप्राणः दुःख अत्र जिह्वामूल्य भवति दुःख इति अनुदर्शनम् सम्यक् अस्ति इदानीं पदच्छेदः एवमस्ति इन्द्रियार्थेषु वैराग्यम् अनहङ्कारः एव च अत्र सर्वं
जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् इति समस्तपदम् अस्ति। अस्तु, इदानीं पदार्थः इन्द्रियार्थेषु, अत्र इन्द्रियविषयेषु वैराग्यम्, अप्रीतिः, अनहङ्कारः, अत्र अभिमानशून्यत्वम्, आसक्तिः, अत्र अनासक्तिः इति भवति। जन्म मृत्यु जरा व्याधि दुःख दोष अनुदर्शनम्, अत्र जनन मरण वृद्धत्व रोग दुःखेषु दोषावलोकनम् इत्येव भवति पदार्थः। अन्वयः एवमस्ति, अत्र इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च, अत्र जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्, आसक्तिः दर्शनम् इत्येव भवति। अग्रिमम् अनन्तरं पश्यामः। इदानीं तात्पर्यम्। इन्द्रियविषयेषु अप्रीतिः भवति, अहङ्कारशून्यत्वम्, अत्र जनन मरण जरा रोग दुःखेषु दोषावलोकनम् अनासक्तिः इति अर्थः भवति। एवमेव अस्ति। अस्तु, अनन्तरम् अत्र इन्द्रियार्थेषु, अत्र शब्दादिषु दृष्टादृष्टेषु भोगेषु विरागभावः, वैराग्यम् अनहङ्कारः, अहङ्काराभावः एव च, अत्र जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्, अत्र जन्म च मृत्युश्च जरा च व्याधयः च दुःखानि च तेषु जन्मादि दुःखान्तेषु प्रत्येकं दोषानुदर्शनम् इत्येव सर्वम्। अत्र जन्मनि, अत्र गर्भवासयोनिद्वारा निस्सरणं दोषः, तस्य अनुदर्शनमालोचनम् इति, तथा मृत्युौ दोषानुदर्शनं, तथा जरायाम्, अत्र प्रज्ञाशक्ति तेजो निरोध दोषानुदर्शनं परिभूतता च इत्येव अर्थः, तथा इति। अनन्तरम् अत्र व्याधिषु शिरोरोगादिषु दोषानुदर्शनं, तथा दुःखेषु अध्यात्म आदिभूतादि दैवनिमित्तेषु अथवा दुःखान्येव दोषः, दुःखदोषः, तस्य जन्मादिषु पूर्ववत् अनुदर्शनमिति। दुःखं जन्म दुःखं मृत्युः, दुःखं जरा दुःखं व्याधयः इत्येव भवति अत्र। अनन्तरं दुःखनिमित्तत्वात् अत्र जन्मादयः दुःखं न पुनः स्वरूपेणैव दुःखम् इति एवं जन्मादिषु दुःखदोषानुदर्शनात् देहेन्द्रियादिविषयभोगेषु वैराग्यम् उपजायते इत्येव भवति। अनन्तरम् अत्र ततः प्रत्यगात्मनि प्रवृत्तिः करणानामात्मदर्शनाय एवं ज्ञानहेतुत्वात् ज्ञानम् उच्यते इति जन्मादि दुःखदोषानुदर्शनम् इत्येव भाष्यमस्ति। इदानीं श्लोकः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। समयः राम भगिनी शक्यते वा? ओके। इन्द्रियार्थेषु वैराग्यम् अनहङ्कारः एव च शक्यते वा? जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। सम्यक्। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च
जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् 1 second. Sorry. इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च अनहङ्कार एव च अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् समापयामः श्वः पश्यामः ओके ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं संघातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु धन्यवादः सर्वेभ्यः धन्यवादः भगिनी धन्यवादः